वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। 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 वृषारूढां शूलधरां
शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं
वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वृषारूढां शूलधरां
शैलपुत्रीं यशस्विनीं विशारूढान् शूलधरां शैलपुत्रीं यशस्विनीम्।